నమో వెంకటేశాయ. వ్యాసాయ విష్ణురూపాయ వ్యాసరూపాయ విష్ణవే. నమో వై బ్రహ్మనిధయే వాసిష్ఠాయ నమో నమః. శ్రీ కలియుగ ప్రత్యక్ష దైవమైనటువంటి శ్రీ వెంకటేశ్వర స్వామివారి యొక్క సన్నిధిలో ఈ రోజున శుక్ల యజుర్వేదములో కాన్వశాఖములో భాగముగా శ్రీ రక్షణా మంత్రములు, వైష్ణవ మంత్రములు, అంతరిక్ష మంత్రములు పారాయణ చేయుచున్నాము. రక్షోహనో బలగహనః ప్రోక్షామి వైష్ణవాన్. రక్షోహనో బలగహనో వానయామి వైష్ణవాన్. రక్షోహనో బలగహనో వస్త్రునామి వైష్ణవాన్. ప్రజల రక్షణ కొరకు, విద్యా రక్షణ కొరకు, దేవాలయాల రక్షణ కొరకు, దేశ భద్రతా రక్షణ కొరకు, విశ్వశాంతి కొరకు ఈ యొక్క రక్షణా మంత్రములు అన్నీ కూడా ఈ రోజున పారాయణ చేయుచున్నాము. కావున భక్త మహాశయులందరూ కూడా వేద పారాయణ శ్రవణాన్ని తిలకించి స్వామివారి యొక్క కృపకు పాత్రులు కాగలరని కోరుచు ఈరోజు వేద పారాయణ ప్రారంభం చేయుచున్నాము. వందేహం మంగళాత్మానం భాస్వంతం వేద విగ్రహం. యాజ్ఞవల్క్యం మునిశ్రేష్టం జిష్ణుం హరిహరప్రభం. జితేంద్రియం జగక్రోధం సదా ధ్యానపరాయణం. ఆనందనిలయం వందే యోగానందమునీశ్వరం. ఏవం ద్వాదశ నామాని త్రికాలే యః పఠేన్నరః యోగీశ్వర ప్రసాదేన విద్యావాన్ ధనవాన్ భవేత్. వేదాంత వేద్యం సకలాగమధ్యం సదా దయా సింధుమనంతరూపం. శ్రీయాజ్ఞవల్క్యం పరిపూర్ణచంద్రం శ్రీమద్గురుం నిత్యమహర్నమామి. గణాన్వా గణపతిగ్రో హవామహే. ప్రియాణాన్వా ప్రియపతిగ్రో హవామహే. నిధీనాన్వా నిధిపతిగ్రో హవామహే. వసో మమ ప్రణోయచ్ఛత్వర్యమా ప్రపూషా ప్రసరస్వతి. ప్రవాగ్దేవీ దదాతు నః. హర్యమణం బృహస్పతిమింద్రం దానాయ చోదయా. వాచం విష్ణుభ్యో సరస్వతీభ్యో సవితారం చ వాజినం. పావకానః సరస్వతీ వాజేభిర్వాజనీవతి. యజ్ఞం వస్తు ధియా వాసుః. తప్తాయాని మేసి విత్తాయాని మేసి. అవాతాన్మావ్యధితమవాతాన్మానాధితం. విదేరగ్నేర్నభో నామాగ్నే అంగిర ఆయునానామ్నేహి. యోస్యాం పృథివ్యామసి యత్తేన దృష్టన్నామ యజ్ఞయంతేన త్వాదాదే. విదేరగ్నేర్నభో నామాగ్నే అంగిర ఆయునానామ్నేహి. యో ద్వితీయస్యాం పృథివ్యామసి యత్తేన దృష్టన్నామ యజ్ఞయంతేన త్వాదాదే. విదేరగ్నేర్నభో నామాగ్నే అంగిర
आयुनानाम्नेहि यस्तृतीयस्याम् पृथिव्यामसि यत्तेन धृष्टन्नाम यज्ञयन्तेन त्वादधे अनगत्वादेव वीतयेसि ज्योत्यासि सपत्नसाहि देवेभ्यः कल्पस्वसि ज्योत्यासि सपत्नसाहि देवेभ्यः शुम्भस्वसि ज्योत्यासि सपत्नसाहि देवेभ्यः शुम्भस्व इन्द्रघोषस्त्वावसोभिः पुरस्तात्पादुप्रजेतास्त्वा रुद्रैः पश्चात्पादो मनोजवास्त्वाभिरुभिर्दक्षिणतः पादो विश्वकर्मात्वादित्यैरुत्तरतः पादो नीलमहं दत्तं वार्पाहिर्धा यज्ञान्निसृजामि सिग्गोह्यासि स्वाहा सिग्गोह्यस्यादित्यवनि स्वाहा सिग्गोह्यासि ब्रह्मवनि क्षत्रवनि स्वाहा सिग्गोह्यासि सुप्रजावनि राजस्पोषवनि स्वाहा सिग्गोह्यस्यावा देवान्यजमानाय स्वाहा भूतेभ्यः स्वाहा ध्रुवोऽसि पृथिवीं दृग्योः ध्रुवक्षिदस्यन्तरिक्षं दृग्योः अच्युतक्षिदासि दिवं दृग्योः अग्नेर्भस्मास्यग्नेः पुरीशमसि युञ्जते मनाभुत युञ्जते धियो विप्रा विप्रस्य बृहतो विपश्चिताः विहोत्रा दधेव युना विदेत यन्महि देवस्या सवितुः परिष्टुतिः इदं विष्णुर्विचक्रमे त्रेधानि दाते पदम् समोल्लमस्य मार्गसुरे स्वाहा इरावती धेनुमतिः भूनज्ञसूयवसिनी मनावेदशस्या यस्कभ्रारोदासी विष्णये दादर्था पृथिवीमभितो मयोखैः स्वाहा देवश्रुतौ देवेष्वाघोषतम् प्राची प्रेतामध्वरम् कल्पयन्ति ऊर्ध्वं यज्ञन्नायतम् आजिह्वरतम् सङ्गोष्ठमावागतम् देवी दुर्ये आयुर्मानिर्वादिष्टम् प्रजाम् मानिर्वादिष्टम् अत्रारमेधाम् अस्मन् पृथिव्याः विष्णोर्नकम् वीर्याणि प्रवोचं यः पार्थिवानि विममे रजागुंसि यो अस्काभायदुत्तारज्ञो सदस्थम् विचक्रमाणस्त्रेधो रोगायो विष्णावे त्वा दिवो वा विष्णुबुध वा पृथिव्या महो वा विष्णुपुरोरन्तरिक्षात् उपाहि हस्तावसोना प्रणस्व प्रयच्छ दक्षिणादोदसंयाद्विष्णावे त्वा
प्रतद्विष्णुस्तवते वीर्येण मृगो न धीमः गोचरो गिरिष्ठाः यस्योरुषु त्रिषु विक्रमाणेष्वभिक्षियन्ति भुवनानि विश्वा विष्णोराटमसि विष्णोस्त्रत्रेष्ठो विष्णोस्योरासि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा देवस्य त्वा सवितुः प्रासवेश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्याम् आदादेनार्यासीदमहज्ञो रक्षासो ग्रीवा अपि गृह्णामि बृहन्नासि बृहद्रावा बृहतीमिन्द्रायवाचम् वद रक्षोहनम् बलगहनम् वैष्णवी इदमहन्तम् बालकमुद्वापामि यन्नो निष्ट्यो यममात्यो निजखाना इदमहन्तम् बालकमुद्वापामि यन्नः समानो यमसामानो निचखाना इदमहन्तम् बालकमुद्वापामि यन्नः स बन्धुर्यमसा बन्धुर्निचखाना इदमहन्तम् बालकमुद्वापामि यन्नः स जातो यमसा जातो निचखानो कृत्याङ्गीरामि स्वरालासि सपत्रः सत्ररालस्य भीमातिः जररालासि रक्षोः सर्वरालस्य मित्रः रक्षोहनो बलगहनः प्रोक्षामि वैष्णवान् रक्षोहनो बलगहनो बालयामि वैष्णवान् रक्षोहनो बलगहनो वस्त्रुणामि वैष्णवान् रक्षोहनौ बलगहना उपादधामि वैष्णवी रक्षोहनौ बलगहनौ पर्योहामि वैष्णवी वैष्णवमासि वैष्णवास्था देवस्य त्वा सवितुः प्रासवेश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्याम् आराधेनार्यासीदमहज्ञो रक्षासो ग्रीवा अपि गृह्णामि यवोऽसि यवयास्मद्वेषो यवयाराति दिवे त्वान्तरिक्षाय त्वा पृथिव्यै त्वा शुन्धन्तान् लोकाः पितृषदानमसि उद्दिवग्रस्तभानान्तरिक्षम् वृणदग्रहस्व पृथिव्याम् युधारस्त्वा मारुतो मीनोतु मित्रावरुणौ ध्रुवेण धर्माणा ब्रह्मवनि त्वा क्षत्रवनि राजस्पोषवनि पर्योहामि ब्रह्मादृग्रोह क्षत्रम् दृग्रोहायद्रग्रोह प्रजाम् दृग्रोह ध्रुवासि ध्रुवोऽस्मिन् यजामान आयताने भूयात् घृतेरद्या वा पृथिवी पूर्येथामिन्द्रस्य छदिरासि विश्वजनस्य छाया
परित्वा गिर्वणो गिरा इमा भवन्तु विश्वताः वृद्धाय मनोवृद्धाय जुष्टाः भवन्तु जुष्टाय इन्द्रस्य स्योरसीन्द्रस्य ध्रुवोऽसि ऐन्द्रमासि वैश्वदेवमासि विभोरासि प्रवाहानो वह्नेरसि हव्यवाहानः स्वात्रोऽसि प्रजेतास्तुभोऽसि विश्ववेदाः उशिगासि कविरङ्गारिरसि बम्भारि अवस्योरासि तुमस्वां सन्ध्योरासि मार्जालीयाः रतधामासि स्वज्योतिः समुद्रोऽसि विश्वव्याजाः अजोऽस्येकपादहीरसि बुद्ध्याः सम्रालासि कृशानः परिषद्योऽसि पवमानः नभोऽसि प्रतक्वा मृष्टोऽसि हव्यसूदानः समोऽप्योऽसि विश्ववेदा ऊनातिरिक्तस्य प्रतिष्ठा अग्रायः सगराः सगारास्थसगारेण नाम्ना रौद्रेणानीकेन पातमाग्नयः पिभृतमाग्नयो नमो भोस्तु मामाहिज्ञोऽशिष्टा ज्योतिरसि विश्वरूपं विश्वेशां देवानाज्ञो सविदो त्वग्गसोमनोकृद्भ्यो द्वेषोऽभ्योऽन्यग्रोतेभ्यः उर्वयन्तासि वरो स्वाहा जुषाणो अप्तुराज्यस्य वेतु स्वाहा अग्नेन या सुपधाराये अस्मान् विश्वानि देववयुनानि विद्वान् युयोह्यस्मज्जोराणमेनो भूयिष्ठान् तेन मा भुक्तिं विधेम अयन्नो अग्निर्वरेव शृणोद्वयं रथः पुरयेतु प्रभिन्दन् अयं वाजाञ्जयतु वाजासाता अयज्ञो शत्रोञ्जयतु जर्होषाणः स्वाहा उरुविष्णो विक्रामस्वो रक्षयायनस्कृधि घृतङ्घ्रोदयो नेऽपि भप्रप्रायज्ञपातिन्द्रिरः स्वाहा देवा सवितरेषते सोमस्तज्ञ रक्षस्वमात्वा रभन्न एकत्वं देव सोमदेवो देवा उपागाः इदमहं मनुष्यान् सह राजस्पोषेण स्वाहा निर्मरो नस्य पाशान्मुच्ये अग्नेर्व्रतपास्त्वे व्रतपाः यादवा तनोर्मय्यभो देशा सार्वयिया मम तनोस्त्वय्यभो दियज्ञसामयी यथा यथन्नो व्रतपते व्रतान्यनो मे दीक्षां दीक्ष
इक्षापातिरमग्रस्तानुतपस्तपस्पतिः उरुविष्णो विक्रामस्वोरुक्षयायनस्कृभि घृतम् घृतयोनेऽपि बप्रयज्ञपादिन्द्रिरः स्वाहा अत्यन्या तन्वाजुषामहे देव वनस्पते देवयज्ञायै देवास्त्वा देवयज्ञायै जुषन्ताम् विष्णवे त्वा वोषाधेत्राय स्वस्वधीते मैनज्ञो हि ज्ञोऽसि दिवम् माले कीलन्तरिक्षम् माहिज्ञोऽसि पृथिव्या सम्भावा अयज्ञो हि त्वा स्वधीतिस्तेति जानः प्रणिनाय महते सौभागाय अतस्त्वन्देव वनस्पते शतवल्शो सहस्रावल्शामिवयज्ञोरोहेम देवस्य त्वा सवितुः प्रासहेष्विनात् बाहुभ्याम् भूष्णोहस्ताभ्याम् आदधेनार्यासीतमहज्ञो रक्षासो ग्रीवा अभिगृह्णामि यवोऽसि यवयास्मद्वेषो यवयाराधिः दिवे त्वान्तरिक्षाय त्वा पृथिव्यै त्वा शुन्धन्तान् लोकाः पितृषदानमसि अग्रे नीराधिस्वावेशवन्ने द्रोणामेतस्या वित्ता दधित्वा स्थास्यति देवस्वा सविता मध्वा रक्तसुभिर्पराभ्यस्तौषादीभ्यः देवाग्रे नास्त्वक्षदान्तरिक्षम् मध्ये पृथिवीमुदारेण दृग्यो हि या वेधामान्यस्मसि गमध्ये यत्र गावो भूरि शृङ्गायासाः अत्र हैतदोरगायस्य विष्णो परमम् पदमवभारि भूरि ब्रह्मवनि त्वा क्षत्रवनि रायस्पोषवनि पर्योहामि ब्रह्मा दृग्रोह क्षत्रम् दृग्रोहाय दृग्रोह प्रजाम् दृग्रोह विष्णो कर्माणि पश्यत यतो व्रतानि पस्पसे इन्द्रस्य युध्यः सखा तद्विष्णो परमम् पदज्ञ सदा पश्यन्ति सूरयाः दिवीव चक्षुरादातम् परिवीरासि परित्वा दैवीर्विशोऽव्ययन्ताम् परिमं यजामानग्योराय मनुष्यान् निवसोनुरस्येषते पृथिव्याम् लोकारण्यस्ते पशुः उपावीर
तस्युपदेवान् दैवेर्विषः प्रागुरुषिजो वह्नितमान् देवत्वष्टर्वसोरमहव्यादे स्वदन्ताम् रेवाकीरमध्वम् बृहस्पते धारयामसोनि अतस्य त्वा देवहविः पाशेन प्रतिमुञ्चामि धर्षान् मानुषः अग्निशोमाभ्याञ्जुष्टन्नियो लक्ष्मी अद्भ्यस्वौषादेभ्यः प्रोक्षाम्यदत्वा माता मन्यथा मनो पिता नु भ्राता स गर्भ्यो नु सखा सयोज्यः अग्निशोमाभ्याम् त्वाजुष्टम् प्रोक्षामि अपाम् प्रेरुरस्यापो देवी सादन्तो स्वात्तम् चित्सत्येव हविः सन्ते प्राणो वातेन गच्छता गौसमङ्गानि यजत्रैः संयजामान आशिषा घृतेनाक्तौ पशुन्द्रायेता गौरेवाकि यजामाने प्रियन्धा आविशा पुरोरन्तरिक्षात् सजोर्देवेन वातेन अस्य हविषस्मनाय जसमस्य तन्वा भव वर्षो वर्षीयसि यज्ञे यज्ञपातिन्धाः स्वाहा देवेभ्यो देवेभ्यः स्वाहा माहिर्भोर्मामृतागुः नमस्तादाना नर्वा प्रेहि घृतस्य कुल्या उपारदस्य पथ्या उपा देवीरापः शुद्धावोर्भगो सुपारिविष्टा देवेषु सुपारिविष्टा भयम् पारिवेष्टारो भूयास्मान् वागन्ते शुन्धामि प्राणन्ते शुन्धामि चक्षुस्ते शुन्धामि श्रोत्रम् ते शुन्धामि नाभिम् ते शुन्धामि मेढ्यम् ते शुन्धामि पायुन्ते शुन्धामि चरित्राग्रस्ते शुन्धामि मनस्त आप्यायताम् वाक्त आप्यायताम् प्राणस्त आप्यायताम् चक्षुस्त आप्यायताम् श्रोत्रन्त आप्यायताम् यत्ते क्रोरम् यदा स्थितम् दत्त आप्यायताम् दत्ते निश्यायताम् दत्ते शुध्यतो समोऽभ्यः ओषधेत्राय स्वस्वधीते मैनज्ञो हिज्ञोऽसि रक्षासाम् भागोऽसि निरस्त गोरक्षाम् येदमहज्ञो रक्षोऽभिनिष्ठामेदमहज्ञो रक्षो बाधे येदमहज्ञो रक्षो धमम् तमो नयामि घृतेन द्यावा पृथिवी प्रोन्वाधाम् वायो वे स्तोकानाम् जुषानो अग्निराज्यस्य वेतु स्वाहा
स्वाहाते ऊर्ध्वनाभसन्मारुतम् गच्छतम् सन्ते मनो मनसा सम्प्राणः प्राणेन गच्छताम् रेणस्य गृष्ट्वा श्रीनात्वापश्वासमारिणन् वातस्य त्वाद्राज्यै भूष्मारगह्या भूष्मणो व्यधिषतो प्रयोगन्द्वेषः घृतङ्घ्रोतमानः पिबत वसा पावानः पिबत अन्तरिक्षस्य हविरासि स्वाहा दिश प्रदिश आदिशो विदिश उद्दिशो दिग्भ्यः स्वाहा ऐन्द्रः प्राणो अंगे अंगे निधीत ऐन्द्र उदानो अंगे अंगे निधीते देवत्वष्टभूरि ते सज्ञो सामेतो सलक्ष्माद्विषो रूपं भवाति देवस्त्रायन्तमवासे सखायो नत्वा माता पितरो वदन्तो समुद्रं गच्छ स्वाहा देवज्ञो सावितारं गच्छ स्वाहा अन्तरिक्षं गच्छ स्वाहा मित्रावरोणो गच्छ स्वाहा अहोरात्रे गच्छ स्वाहा छन्दागोंसि गच्छ स्वाहा पृथिवी गच्छ स्वाहा सोमं गच्छ स्वाहा यज्ञं गच्छ स्वाहा नभो दिव्यं गच्छ स्वाहा अग्निं वैश्वानरं गच्छ स्वाहा मनो मेहाद्यच्छ दिवं ते धूमो गच्छ त्वन्तरिक्षं ज्योतिः पृथिवीं भस्मना प्रोणः स्वाहा मापो वौषाधीर्यज्ञो धाम्नो धाम्नो राजगस्ततो वरुणनो मुञ्च यदाहुरग्न्या इति वरुणेति शपामहे ततो वरुणनो मुञ्च सुमित्रिया न आपोषाधयः सन्तु दुर्मित्रियास्तस्मै सन्तु योऽस्मान् वेष्टियं च वयं विष्मः इदमापः प्रवाहत यत्किञ्च दुरितं मयि यद्वाहमाभिदुद्रोहयद्वा शेपभूतान् रोदम् हविष्माभिरिमा आपो हविष्मान् आविवासति हविष्मान् देवो अध्वरो हविष्मान् अस्तु सूर्यः अग्नेर्वोमन्नग्रहस्य सदा साधयामि इन्द्राण्योर्भागधेयीस्थवित्रावरोणयोर्भागधेयीस्थविश्वेषां देवानां भागधेयीस्था अमूर्या उपसूर्येयाभिर्भासूर्यः सह तानो हि
अध्वरम् हृदे त्वा मनसे त्वा दिवे त्वा सूर्याय त्वा ऊर्ध्वो अध्वरम् दिवि देवेषु होत्रायच्छा सोमराजन् विश्वास्त्वम् प्रजाभुवरोह विश्वास्त्वम् प्रजाभुवरोहन्तु शृणोत्वग्निः समिधाहवम् मे शृण्वन्वापोऽधिशनाश्च देवी श्रोताग्रामाणो विदुषो न यज्ञज्ञो शृणोतु देवः सविताहवम् मे स्वाहा देवीरापोऽन्नपाद्यो ऊर्मिर्हाविष्याः इन्द्रियावान्मदिन्दामः तम् देवेभ्यो देवत्रादात शुक्रपेभ्यः येषाम् भागस्थस्वाहा कार्षीरसि समुद्रस्य त्वाक्षित्या उन्नायामि समापो अद्भिरग्मत समोषादिभिरोषाभिः यमग्रे वृत्सुमध्यमभावाजेषु यञ्जुनाः सयन्ताशश्वातीर्षस्वाहा देवस्य त्वा सभितुः प्रासहेष्विनार्बाहुभ्याम् पूष्णोहस्ताभ्याम् आदादे रामासि गभीरमिममध्वरम् कृधीन्द्राय सुषोतामम् उत्तमेन परिणोर्जस्वन्तम् मधुमन्तम् पयस्वन्तम् निग्राभ्यास्थदेव श्रुतस्तर्पयातमा मनो मे तर्पयत वाचम् मे तर्पयत प्राणम् मे तर्पयत चक्षुर् मे तर्पयत श्रोत्रम् मे तर्पयत आत्मानम् मे तर्पयत प्रजाम् मे तर्पयत पशून् मे तर्पयत गणान् मे तर्पयत गणा मे मा विद्रोषन् इन्द्राय त्वा वसोमते रुद्रवात इन्द्राय त्वादित्यवाते इन्द्राय त्वाभिमातिघ्नेश्येनाय त्वा सोमभृतेऽग्नये त्वा रायस्पोषते यत्ते सोमधिविद्योतिर्यत्प्रोथिव्यायुरा अन्तरिक्षे तेनास्मै यजमानायोरुराये कृत्यभिधात्रेवोचः स्वात्रास्थावृत्रतुरो राधो गोर्ता अमृतस्य पत्रीः तादेवीर्देवत्रेवम् यज्ञन्नायतोपाहोता सोमस्य पिबता मा भेर्मा संवित्था ऊर्जम् धस्वदिशाने वीड्वी सदीवीरयेधामोर्जम् दधाताम् पाप्माहतो न सोमाः प्रागपागुदागधराक् सर्वदा
स्वादिश आधावन्तो अम्बरिष्वरसमरीर्वीरा त्वमङ्गप्रजग्राजिषो देवः साविष्ठमत्यम् न त्वदन्यो माघवन्नस्ति मर्दितेन्द्रप्रवीमिते वचाः वाचस्पताये पवस्ववृष्णो अग्राशुभ्याङ्गभस्तिभूतः देवो देवेभ्यः पवस्वयेषाम् भागोऽसि मधुमतीर्नयिषस्कृधी यत्ते सोमादाभ्यन्नामजाडोभितस्मै सोम सोमाय स्वाहा स्वाहोरन्तरिक्षमन्वे विश्वाङ्ग्रोतोऽसि विश्वेभ्य इन्द्रियेभ्यो दिव्येभ्यः पार्थिवेभ्यः मनस्वाष्टु स्वाहा स्वभवः सूर्याय देवेभ्यस्त्वामरीचिपेभ्यो देवाग्गो यस्मै वेले तत्सत्यमोपरिप्लुता भङ्गेन हतोऽसौ फट्प्राणायत्वा ध्यानायत्वा उपयामगोहीतोऽस्यन्तर्यच्छ भगवन् पाहि सोमम् पुरुष्यरायो रेषो यजस्वा अन्तश्चेत्या पृथिवी दाधाम्यन्तर्दाधाम्यर्वन्तरिक्षम् सजोर्देवेभिरवरैः परैश्चान्तर्यामे माघवन्मादयस्व स्वान्तरिक्षमन्वे विश्वाङ्ग्रोतोऽसि विश्वेभ्य इन्द्रियेभ्यो दिव्येभ्यः पार्थिवेभ्यः मनस्वाष्टु स्वाहा स्वभवः सूर्याय देवेभ्यस्त्वामरीचिपेभ्यः उदानाय त्वा आवायो भूषशुचिपावनः सहस्रम् ते नियतो विश्ववारा उपो ते अन्धो मध्यामयामि यस्या देवदभिषेको रवेयम् वायवे त्वा इन्द्रावायो इमे सुता उपप्रयोभिरागातम् इन्द्रावो वामुषन्तिः उपयामगृहीतोऽसि वायवा इन्द्रवायुभ्याम् त्वैषते योनिः सजोषोभ्याम् त्वा अयम् वा मित्रावरुणा सुतः सोमारुता वृथा ममे देह श्रोतगोहरम् उपयामगृहीतोऽसि मित्रावरुणाभ्याम् त्वा रायावयज्ञसा सवाज्ञा सोमदेमहं येन देवाय वासे न गावाः तां धेनुं मित्रावरुणायुवन्नो विश्वाधत्तमनाभस्फुरन्ति येष ते यो निर्हृतायुभ्याम् त्वा यावाङ्कषा मधो
सत्यश्वेना सोनृतावती तया यज्ञं मे मिक्षतम् उपयामयो हीनो यस्मिभ्यां वैशदेयो निर्माद्वीभ्यां तं रत्नथा पूर्वथा विश्वथेमथा ज्येष्ठदादिं बर्हिषरग्रस्वर्विगम् प्रतीचेनं व्रजनं दोहते धुनि मासुं जयन्तमनुया सुवर्धासे वपयामयो हीतोऽसि षण्डायत्वा येष तेयो निर्वेरतां भाग्यवामृष्टः षण्डो देवास्वा शुक्रमा प्रदायन्वना धृष्टासि सुवीरो वीरान् प्रजनयन् परियभिरायस्पोषे न यजमानम् सञ्जग्मानो दिवा पृथिव्या शुक्रः शुक्रशोऽधिष्ठानिरस्तः षण्डः शुक्रस्याधिष्ठानामसि अच्छिन्नस्य ते देव सोम सुवीर्यस्य राजस्पोषस्य दधितारस्यामा सा प्रथमा जग्स्क्रोतिर्विश्ववारास प्रथमो वरुणो मित्रो अग्निः स प्रथमो बृहस्पतिश्चिकित्वाग्रस्तस्मादिन्द्राय सुतमाजोहोत स्वाहा तृम्बन्तो होत्रामधोर्यत्स्विष्टं यत्सुभृतं यत्स्वाहा अयं येनश्चोदयत् पृश्ने गर्भात् ज्योतिर्जरायो रजसो विमाने इममभाग्यो सङ्गमे सूर्यस्य दिशन्न विप्रामतिभिरिहन्ति उपयामयो हीतोऽसि स्वर्गायत्वा मनोनयेषु हवानेषु दिग्मं विपश्यत्या वरुधो द्रवन्दा आयश्चर्याभिस्तु विभृम्नो अस्याश्रीनितादिसङ्गभस्तु एष ते योनिप्रजा पार्यवामृष्टो मर्को देवास्त्वा बन्धिवा प्रणायन्त्वना धृष्टासि स्वप्रजा प्रजा प्रजनयन् परियभिरायस्पोषे न यजमानम् सञ्जग्मानो दिवा पृथिव्या मन्थिषोऽतिशानिरस्तो मर्को मन्थिनोऽधिष्ठानामसि अच्छिन्नस्य ते देव सोम सुवीर्यस्य राजस्पोषस्य दधितारस्यामा सा प्रथमा जग्स्क्रोतिर्विश्ववारास प्रथमो वरुणो मित्रो अग्निः स प्रथमो बृहस्पतिश्चिकित्वाग्रस्तस्मा इन्द्राय सुतमाजोहोत स्वाहा तृम्बन्तो होत्रामधोर्यत्स्विष्टं यत्सुभृतं यत्स्वाहा ये वासोऽधिम्येकादशस्थपृथिव्या मध्येकादशस्था अप्सुक्षितो महिनैकादशस्थदेवा
यज्ञमिमञ्जोषध्वम् उपयामरोहितोऽस्याग्रयणोऽसि स्वाग्रयणः पाहि यज्ञम् पाहि यज्ञपातिम् विष्णुस्त्वामिन्द्रियेण पातु विष्णुम् त्वम् पाह्यभिसवानानि पाहि सोमः पवते सोमः पवते सोमः पवते वस्मै ब्रह्माणे पवते स्मै क्षत्राय पवते स्मै सुन्वते यजमानाय पवते यश ऊर्जे पवतेभ्यवोषादिभ्यः पवतेभ्यः पृथिवीभ्याम् पवते सुभूताय पवते ब्रह्मवर्चसाय पवते विश्वेभ्यस्त्वा देवेभ्यः एष तेयो निर्विश्वेभ्यस्त्वा देवेभ्यः उपयामगृहीतोऽसीन्द्राय त्वा बृहद्वा देवयस्वतमुत्थायवम् गृह्णामि यत्त इन्द्र बृहद्वयस्तस्मै त्वा विष्णवे त्वैष तेयो निरुक्तेभ्यस्त्वा देवेभ्यस्त्वा देवायवम् गृह्णामि यज्ञस्यायोषे मित्रावरुणाभ्याम् त्वा देवायवम् गृह्णामि यज्ञस्यायोषे इन्द्राय त्वा देवायवम् गृह्णामि यज्ञस्यायोष इन्द्राग्निभ्याम् त्वा देवायवम् गृह्णामि यज्ञस्यायोषे इन्द्राय त्वा देवायवम् गृह्णामि यज्ञस्यायोष इन्द्रावरुणाभ्याम् त्वा देवायवम् गृह्णामि यज्ञस्यायोषे इन्द्रास्पतिभ्याम् त्वा देवायवम् गृह्णामि यज्ञस्यायोष इन्द्रा विष्णुभ्याम् त्वा देवायवम् गृह्णामि यज्ञस्यायोषे मूर्धानम् दिवो आरतिम् पृथिव्या वैश्वानरभृत आजातमग्निम् कविज्ञसम्राजमतिथिम् जनानामासन्नापात्रम् जनयन्त देवाः उपयामरोहितोऽसि ध्रुवोऽसि ध्रुवक्षेतध्रुवाणाम् ध्रुवतमोच्युतानहमच्युतक्षित्वा एष तेजो निर्वैश्वानराय त्वा ध्रुवम् ध्रुवेण मनसा वाचा सोममवानयामि अथा न इन्द्र इद्विषो सभद्राः समानसस्करातो यस्ते रत्सस्कन्दादियस्ते अग्रशुक्रावच्युतोऽधिशनायोरुपस्थारो अध्वर्योर्वापरिवायः पवित्रात्तन्ते जुहोमि मनसा वषट्कृतज्ञस्वाहा देवानामुत्क्रमाणमसि उपयामगोहीतोऽसि मधावे त्वोपयामगोहीतोऽसि माधवाय त्वा उपयामगोहीतोऽसि शुक्राय त्वोपयामगोहीतोऽसि शुचाय त्वा उपयामगोहीतोऽसि नभावे त्वोपयामगोहीतोऽसि नभस्याय त्वा उपयामगोहीतोऽसीशे त्वोपयामगोहीतोऽस्योर्जे
तपस्यायत्वा उपयामरोहितोऽसि तपसे त्वोपयामरोहितोऽसि तपस्यायत्वा उपयामरोहितोऽस्य ग्रहदस्पतये त्वा इन्द्राग्नि आगातग्रसुतङ्गेर्भिर्नभो वरेण्यम् अस्य वातं धिये शिदा उपयामरोहितोऽसीन्द्राग्निभ्याम् वैषते योनिरिन्द्राग्निभ्याम् त्वा आघाये अग्निविन्दते शृणन्ति बर्हिलानुषको येषामिन्द्रो युगासखा उपयामरोहितोऽस्यग्नीन्द्राभ्याम् वैषते योनिरग्नीन्द्राभ्याम् त्वा ओमासश्चर्षणे धृतो विश्वे देवास आगाता दाशुषस्सुतम् उपयामरोहितोऽसि विश्वेभ्यस्त्वा देवेभ्यः येषते योनिर्विश्वेभ्यस्त्वा देवेभ्यः यो शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिः शान्तिरेव शान्तिः श्रियकान्ताय कल्याणनिधये निधयेऽखिलाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ओम्।